वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। वंदे लक्ष्मीपतिं देवं शंखचक्रगदाधरं विद्यामूर्तिं हयग्रीवं शब्दार्थज्ञानलब्धये अमृताध्मातमेघाभम् अमृताहरणं विभुं पाञ्चरात्रागमाचार्यं वन्दे वैकुण्ठभूपतिं नमः सकलकल्याणदायिने शेषशायिने निर्मलानन्दकल्याणनिधये विष्णवे नमः नमः सकलकल्याणदायिने चक्रपाणये विषयार्णवमग्नानां समुद्धरणहेतवे शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्वरदवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। हरिः ओं तत्सत् श्री गोविंद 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 अस्य श्री भगवतः महापुरुषस्य विष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने व्यावहारिक प्रभवादि षष्ठिसंवत्सराणां मध्ये श्रीक्रोधिनाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे शुक्लपक्षे दशम्यां शुभतिथौ वासरः बृहस्पतिवासरयुक्तायाम् आश्लेषा नक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकरण शुभयोग शुभकरण एवं गुण सकल विशेषण विशिष्टायाम् अस्यां दशम्यां शुभतिथौ श्रीभगवतः श्रीवासुदेवस्य दिव्याज्ञया श्रीवासुदेवप्रीत्यर्थम् अस्य देवदेवस्य भगवतो वासुदेवस्य श्रीभूमिनीला गोदा पद्मावती नायिका समेत श्री श्रीनिवास स्वामी सन्निधौ अस्याः देवदेव्याः भगवत्याः श्री पद्मावती नायक्याः प्रीत्यर्थं राजराष्ट्राभिवृद्ध्यर्थं लोकक्षेमार्थं कल्याण महोत्सव कर्मणि कल्याणोत्सवत्तुक्कु समर्पित उभयकारर्गळ मी गोत्रं पेरु नक्षत्रं మీ శ్రీమతి యొక్క పేరు నక్షత్రం పిల్లల యొక్క పేరు నక్షత్రం రాశిని మనసులో స్మరించుకోవలసిందిగా కోరుచున్నాము. అమ్మవారిని స్వామివారిని ప్రార్థించవలసిందిగా కోరుచున్నాము. கல்யாணோத்சவத்துக்கு சமர்ப்பித்த உபயக்காரர்கள் உங்கள் கோத்திரம் பேரு நட்சத்திரம், உங்கள் வீட்டில் அவங்களுடைய பேரு நட்சத்திர ராசி, குழந்தைகளுடைய பேரு நட்சத்திர ராசியை மனசில் நினைத்து கொள்ளும்படி கேட்டுக்கொள்கிறோம்.
सर्वेषां भक्तानां क्षेमस्थैर्य वीर्यविजय आयुः आरोग्य ऐश्वर्यानाम् अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं राजद्वारे सर्वकार्यानुकूल सिद्ध्यर्थं अरोग दृढगात्र वज्र शरीरता सिद्ध्यर्थं श्री पद्मावती नायिका समेत श्रीनिवास स्वामी परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थं श्रीपांचरात्र भगवत्शास्त्रोक्त विधानेन कल्याण महोत्सवम् आचार्य मुखेन करिष्ये श्री पद्मावती प्रीयतां प्रीयतां भगवती पद्मावती मंगलवाद्यम
अमृतेन मधुमते मधुमता सृजामि सज्ञो सोमेन सोमोऽस्यश्वेभ्यां पच्चस्व सरस्वत्यै पच्चस्व ग्राह्य सूत्रां पच्चस्व पारेदोषं यदा सुतज्ञो सोमो य उत्तमग्रहवे धन्वायो नर्गो अप्सन्तरा सुषावसो ममद्रेभिः वायो पोतः पवित्रेण सोमो अधिद्रुतः इन्द्रस्य युज्यः सखाः वायो पोतः पवित्रेण प्रत्यं सोमो अधिद्रुतः इन्द्रस्य युज्यः सखाः कुवेदङ्गयवामन्तो यवञ्चिद्यथादां यानुपूर्वं वियोया इहेषां कृणये भोजनानि ये परेष नम उक्तिर्न जग्मुः उपयामगृहेतोऽस्यश्वेभ्यां त्वा सरस्वत्यै केम्रायत्वा सूत्रां येषते योनिस्तेजसे त्वा वीर्यायत्वा बलायत्वा नानाहि वान् देवहे तज्ञ सदस्कृतं मासग्र सृक्षाधां परमे यो मन् स्वरा त्वमसे सुष्मिने सोम येष मामाहिग से स्वां योनि मा विसन्ति उपयामगृहेतोऽस्याश्विनं तेजः सारस्वतं वीर्यमेन्द्रं बलम् येषते यो निर्मोदाय त्वानन्दाय त्वामहसे त्वा तेजोऽसि तेजोमये देहि वीर्यमसि वीर्यं मयि देहि बलमसि बलं मयि देह्योजो स्योजो मयि देहि मन्योरसि मन्यं मयि देहि सहोऽसि सहो मयि देहि व्याघ्रं विषोजको भौ मृगं च रक्षति शेनं पातत्रिणग्गसिंहग्गसेमं पात्वग्गः सः यदा पिपेषा मातरं पुत्रः प्रमोदितोऽधयम् एतत्तदग्न अनृणो भवाम्यहतो पितरो मया सम्प्रचस्थसम्मा भद्रेण पृङ्क्ता निप्रचस्थविमा पापेन पृङ्क्ता देवा यज्ञमादन्वत भेषजं भिषजाश्विना वाचा सरस्वते भिषगिन्द्रो येन्द्रियाणि दधतः दीक्षाये रूपज्ञसष्पाणि प्रायणे यस्य तोक्माने क्रयस्य रूपज्ञ सोमस्य लाजा सोमाग्नशवो मधु आदित्यारूपं मासारं महावीरस्य नग्नः रूपमुपसदामेतत्तिस्रो रात्रे सुरासुता सोमस्य रूपं क्रेतस्य परिष्वत्परिषिच्यते अश्वेभ्यां दुग्धं भेषजमिन्द्रायैन्द्रज्ञ सरस्वत्या आसन्दे रूपज्ञ राजासन्दै
वेद्यै कुम्भे सोराधाने अन्तार उत्तर वेद्यारोपङ्गारोतरोभिषग वेद्या वेदे समाप्यते बर्हिषा बर्हिरिन्द्रियम् योपेन योपाप्यते प्रणेतोरग्निरग्निना हविर्धान यदश्विनाग्नेद्रै यत्सरस्वती इन्द्रायैन्द्रग्न सदस्कृतं पत्नीशालं गार्हपत्यः प्रेषेभ्यः प्रेषाणाः प्नोत्या प्रेभिराप्रेर्यज्ञस्य प्रयाजेभिरनुयाजान्वषट्कारेभिराहुतेः पशुभ्यः पशूनाः प्नोति पुरोलाशर्हवेज्ञस्य छन्दोभिः सामिधेनेर्याज्याभिर्वषट्कारान् धानाकारम्भः सक्तावः परे वापपयो दधि सोमस्य रूपज्ञ हविष आमिक्षावाजेनं मधु दानानाज्ञरूपं बदरमुपवागाकरम्भस्य पयसो रूपं यद्यवा दध्नो रूप कर्कन्धूने सोमस्य रूपं माजेनग्न सौम्यस्य रूपमामिक्षा आश्रावयते स्तोत्रिया प्रत्याश्रावो अनारोपः यजते धायारोपं प्रागाधाय यजामः अर्धरचरुग्धानाग्रूपं पदैराप्नोति निविदाः प्रणवे शस्त्रानाग्रूपं पयसा सोम आप्यते अश्वेभ्यां प्रातः सवनमिन्द्रेणेन्द्रं माध्यं दिनम् वैश्वदेवज्ञ सरस्वत्या तृतीयमाप्तज्ञ सवनम् वायव्यैर्वायव्यान्याप्नोति सतेन द्रोणकलशम् कुम्भेभ्यामभ्रणौ सुते स्थालेभ्यस्थालेराप्नोति यजर्भ्यराप्यन्ते ग्रहे स्तोमाश्च विष्टुतेः छन्दोभिरुग्धा शस्त्राणि साम्नावभृथ आप्यते इलाभिर्भक्षानाप्नोति सोक्तभाग्यनाशिषः संयुना पत्न्या संयाजान् समिष्टयजुषा सग्नस्ताम् व्रतेन दीक्षामाप्नोति दीक्षयाप्नोति दक्षिणाम् दक्षिणा श्रद्धामाप्नोति श्रद्धया सत्यमाप्यते एतावद्रूपं यज्ञस्य यद्देवैर्ब्रह्मणा कृतं तदेतत्सर्वमाप्नोति यज्ञे सोत्रामणे सुते सुरावन्दं बर्हिषदग्न सुवेरै यज्ञज्ञ हिन्वन्दे महिषा नमोभिः दधाना स्वामं दिवि देवता सुमदेमेन्द्र यजमाना स्वर्गाः यस्ते रसः सम्भृत ओषधेषु सोमस्य सूक्ष्म स्वरया सुतस्य
तेन जन्मयजमानं मदेन सरस्वतीमश्विना इन्द्रमग्निम् यमश्विना नमो जरासुरादधि सरस्वत्यसो नोदिन्द्रियाय इमन्दग्न शुक्रं मधुमन्तमिन्दुग्न सोमज्ञ राजानमिह भक्षयामि यदत्र रिक्तग्रसेन सुतस्य यदिन्द्र अपि बच्छचेभिः अहं ददस्य मनसा शिवेन सोमज्ञ राजानमिह भक्षयामि पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपेतामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्नमे मदन्त क्षन् पितरो मे मदन्त पितरो ते तृपन्त पितराः पितरश्रं दध्वम् पुनन्तो मा पितरः सोम्यासः पुनन्तो मा पितामहः पुनन्तो प्रपेतामहः पवित्रेण शतायुषा पुनन्तो मा पितामहः पुनन्तो प्रपेतामहः पवित्रेण शतायुषा विश्वमायुर्वैष्णवे अग्न आयोग्नशिपवस आसुवोर्जमिषञ्जनः आरे बाधस्वदुच्छुनाम् पुनन्तो मा देवजनाः पुनन्तो मनसा धियः पुनन्तो विश्वाभूतानि जातवेदः पुनेहि मा पवित्रेण पुनेहि मा शुक्रेण देवदेद्यत् अग्ने क्रत्वा क्रतोऽग्नरणो यत्ते पवित्रमर्चष्यग्नमितादमन्तरा ब्रह्मतेन पुनेमहे उभाभ्यां देव सवितः पवित्रेण सवेन च देवी पूर्णदे देव्यागाद्यस्याः मिमा भक्ष्यस्तन्वो वेदपृष्ठा तया मदन्तस्सदमादेषु वयज्ञस्यामपतयोरहीनाम् ये समानाः समानसः पितरो यमराज्ये तेषां लोकस्वधा नमो यज्ञो देवेशो कल्पताम् ये समानाः समानसो जीवा जीवेशो मामकाः तेषाज्ञश्रेर्मये कल्पतामस्मिन् लोके शतज्ञसमाः श्रुति आषणवं पितॄणामहं देवानामुतमर्त्यानां ताभ्यामिदं विश्वमेजत्समेति यदन्तरा पितरं मातरं च इदग्हविः प्रजननम् अस्तु दशभिरग्न सर्वागणग्नस्वस्तये आत्मसने प्रजासने पशुशने लोकशन्या भयसने अग्निः प्रजां बाहुलां मे करोत्वन्नं पयोरेतो अस्मासु धत्ता उदेरतामवर उत्परास उन्मध्यमा पितरः सौम्यासः असुंय इयुरावृकार तज्ञास्तेनो वन्दो पितरो हवेश त्वग्सोमप्रचेकितो मनीषा त्वग्रज्येष्ठमनो नेषिपन्था तव प्रणेते पितरो न इन्दो देवेश रत्नामभजं दधिराः
त्वया हि न पितरः स्वमपूर्वे कर्माणि चक्रः पावमान धीराः मण्वन्नवातः परिधिज्ञरपोर्णुभिरेभिरश्वेर्मघवा भवानः त्वग्ने सोमपितृभ्यः संविधानो नद्या वा पृथिवी आततन्था तस्मै द इन्दो हविषा विधेम वयज्ञस्याम पतयोरयीनाम् एषा मानः समानसः पितरो यमराज्ये तेषां लोकस्वधानमो यज्ञो देवेषु कल्पताम् एषा मानः समानसो जीवा जीवेषु मामकाः तेषाज्ञश्रेर्मये कल्पतामस्मिन् लोके शतज्ञसमाः विश्रुते अशृणवं पितॄणामहं देवानामुतमर्त्यानाम् ताभ्यामिदं विश्वमे जत्समेति यदं तरा पितरं मातरं च इदग्हविप्रजननं मे अस्तु दशभिरग्न सर्वगणग्स्वस्तये आत्मसने प्रजासने पशुशने लोकशन्यभयशने अग्निप्रजां बाहुलां मे करोत्तन्नं पयोरेतो अस्मासु दत्ता न असोमयाजीत्यसोमयाजी समिति नयेत् अनागतमित्यनागतं पै एतस्य पयः यः असोमयाजीत्यसोमयाजी यत् असोमयाजीत्यसोमयाजी सन्नयेदिति सम्नयेत् परिमोष इति परिमोषः एव सः अनृतं करोति अथो इति परेति एव सिच्यते सोमयाजीति सोमयाजी एव समिति नयेत् पयः वै सोमः पयः सान्नाय्यमिति साम्नाय्यं पयसा एव पयः आत्मन् धत्ते एवीति वै एतं प्रजयेति प्रजया पशुभिरिति पशुभिः अर्धयति वर्धयति अस्य भ्रारुव्यं यस्य हविः निरुक्तमिति निः उक्तं पुरस्तात् चन्द्रमाः अभीति उदेतीत्युत एति त्रेधा तण्डुलान् वीति भजेत् ये मध्यमाः स्युः तान् अग्नये दात्रे पुरोडाशम् अष्टाकपालमित्यष्टाकपालं कुर्यात् ये स्थविष्ठाः तान् इन्द्राय प्रदात्र इति प्रदात्रे दधन् चरुं ये अनिष्ठाः तान् विष्णवे शिपिविष्टायेति शिपिविष्टाय श्रुते चरुम् अग्निः एव अस्मै प्रजामिति प्राजां प्रजनयतीति प्राजनयति वृद्धाम् इन्द्रः प्रेति यच्छति यज्ञः वै विष्णुः पशवः शिपिः यज्ञे एव पशुषु प्रतीति तिष्ठति न द्वे इति यजेत यत् पूर्वया सम्प्रतीति सम्प्रति यजेत उत्तरयेत्युत तरया छम्बट कुर्यात् यत् उत्तरयेत्युत तरया सम्प्रतीति सम्प्रति यजेत पूर्वया छम्बट कुर्यात् न इष्टिः भवति न यज्ञः तत् अन्विति ह्रीतमुखीति ह्रीतमुखी अपगल्भ इत्यपगल्भः जायते एकाम् एव यजेत प्रगल्भ इति प्रगल्भः अस्य जायते अनादृत्येत्यनादृत्या तत् द्वे इति एव यजेत यज्ञमुखमिति यज्ञमुखम् एव पूर्वया आलभत इत्यालभते यजते उत्तरयेत्युत तरया देवता आह एव पूर्वया अवरुन्ध इत्यवरुन्धे इन्द्रियम् उत्तरयेत्युत तरया देवलोकमिति देवलोकम् एव पूर्वया अभिजयतीत्यभिजयति मनुष्यलोकमिति मनुष्यलोकम् उत्तरयेत्युत तरया भूयसः यज्ञक्रतूनिति यज्ञक्रतून् उपेति एति एषा वै सुमना इति सुमना आह नाम इष्टिः यम् अद्य ईजानम्
पश्चात् चन्द्रमाः अभीति उदेतीत्युत एति अस्मिन् एव अस्मै लोके अर्धुकं भवति दाक्षायन यज्ञेनेति दाक्षायन यज्ञेन सुवर्गकाम इति सुवर्गा कामः यजेत पूर्णमास इति पूर्णमासे समिति नयेत् मैत्रा वरुण्येति मैत्रा वरुण्या आमिक्षया अमावास्यायामित्यमावास्यायां यजेत पूर्णमास इति पूर्णमासे वै देवानां सुतः तेषाम् एतम् अर्धमासमित्यर्धमासं प्रसुत इति प्रसुतः तेषाम् मैत्रा वरुणीति मैत्रा वरुणी वशा अमावास्यायामित्यमावास्यायाम् अनुबन्ध्येत्यनुबन्ध्यायत् पूर्वेद्युः यजते वेदिम् एव तत् करोति यत् वत्सान् अपाकरोतीत्यपाकरोति सदोहविर्धाने इति सदः हविर्धाने एव समिति मिनोति यत् यजते देवैः एव सुत्यां समिति पादयति सः एतम् अर्धमासमित्यर्धमासं सधमादमिति सधमादं देवैः सोमं पिबति यत् मैत्रा वरुण्येति मैत्रा वरुण्या आमिक्षया अमावास्यायामित्यमावास्यायां यजते या एव असौ देवानां वशा अमावास्येत्यमावास्या अनुबन्ध्येत्यनुबन्ध्यायत् अमावास्यायामित्यमावास्यायाम् अनुबन्ध्येत्यनुबन्ध्यायत् पूर्वेद्युः यजते वेदिम् एव तत् करोति यत् वत्सान् अपाकरोतीत्यपाकरोति सदोहविर्धाने इति सदः हविर्धाने एव समिति मिनोति यत् यजते देवैः एव सुत्यां समिति पादयति सः एतम् अर्धमासमित्यर्धमासं सधमादमिति सधमादं देवैः सोमं पिबति यत् मैत्रा वरुण्येति मैत्रा वरुण्या आमिक्षया अमावास्यायामित्यमावास्यायाम् यजते या एव असौ देवानां वशा अनुबन्ध्येत्यनुबन्ध्या असो इति एव एषा एतस्य साक्षादिति स अक्षात् वै एषः देवान् अभ्यारोहतीत्यभि आरोहति यः एषां यज्ञम् अभ्यारोहतीत्यभि आरोहति यथा खलु वै श्रेयान् अभ्यारूढ इत्यभि आरूढः कामयते तथा आकरोति यदि अवविध्यतीत्यवविध्यति पापीयान् भवति यदि न अवविध्यतीत्यवविध्यति सदृङ् सदृङ् व्यावृत्काम इति व्यावृत्कामः एतेन यज्ञेन यजेत क्षुरपविरिति क्षुरापविः हि एषः यज्ञः ताजक पुण्यः वा भवति प्रेति वा आमीयते तस्य एतत् व्रतं न अनृतं वदेत् न मागुंसम् अश्नीयात् न स्त्रियम् उपेति इयात् न अस्य पल्पूलनेन वासः पल्पूलयेयुः एतत् हि देवाः सर्वं न कुर्वन्ति एषः वै देवरथ इति देवरथः यत् दर्शपूर्णमासाविति दर्शपूर्णमासौ यः दर्शपूर्णमासाविति दर्शपूर्णमासौ इष्ट्वा सोमेन यजते रथस्पष्ट इति रथस्पष्टे एव अवसान इत्यवसाने एवरे देवानाम् अवेतिष्यति एतानि वै अङ्गापरोगुंषीत्यङ्गापरोगुंषी यत् दर्शपूर्णमासाविति दर्शपूर्णमासौ यः एवं विद्वान् दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते अङ्गापरोगुंषीत्यङ्गापरोगुंषी एव संवत्सरस्येति संवत्सरस्य प्रतीति दधाति
एतौ वै संवत्सरस्येति संवत्सरस्य चक्षुषी इति यत् दर्शपूर्णमासाविति दर्शपूर्णमासौ यः एवं विद्वान् दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते ताभ्याम् एव सुवर्गमिति सुभागं लोकम् अन्विति पश्यति एषा वै देवानां विक्रान्तिरिति विक्रान्तिः यत् दर्शपूर्णमासाविति दर्शपूर्णमासौ यः एवं विद्वान् दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते देवानाम् एव विक्रान्तिमिति विक्रान्तिम् अनुवीति क्रमते एषः वै देवयान इति देवायानः पन्थाः यत् दर्शपूर्णमासाविति दर्शपूर्णमासौ यः एवं विद्वान् दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागुस्तेजस्वानातपग्युस्तपन्नभितपन् रोचनो रोचमानः
शोभनः शोभमानः कल्याणः एषा वै देवानाम् विक्रान्तिरिति विक्रान्तिः यत् दर्शपूर्णमासाविति दर्शपूर्णमासौ यः एवं विद्वान् दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते देवानाम् एव विक्रान्तिमिति विक्रान्तिम् अनुवीति क्रमते एषः वै देवयान इति देवायानः पन्था आहायत् दर्शपूर्णमासाविति दर्शपूर्णमासौ यः एवं विद्वान्
दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते यः एव देवयान इति देवायानः पन्थ आहातं समारोहतीति समारोहति एतौ वै देवानां हरि इति यत् दर्शपूर्णमासाविति दर्शपूर्णमासौ यः एवं विद्वान् दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते यौ एव देवानां हरि इति ताभ्याम् एव एभ्यः हव्यं वहति एतत् वै देवानाम् आस्यं यत् दर्शपूर्णमासाविति दर्शपूर्णमासौ यः एवं विद्वान् दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते साक्षादिति साक्षात् एव देवानाम् आस्ये जुहोति एषः वै हविर्धानीति हविः धानी यः दर्शपूर्णमासयाजीति दर्शपूर्णमासयाजीति दर्शपूर्णमासयाजी सायं प्रातरिति सायं प्रातः अग्निहोत्रमित्यग्निहोत्रं जुहोति यजते दर्शपूर्णमासाविति दर्शपूर्णमासौ अहरहरित्यः अहः हविर्धानिनामिति हविः धानिनां सुतः यः एवं विद्वान् दर्शपूर्णमासाविति दर्शपूर्णमासौ यजते पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा